परमजी शक्तितः 2023 डिसेम्बर् मासः सफलः अभवत्। अत एव मासिक परम निवेदनः। परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदं शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। परम जी, अस्मिन् परम निवेदने स्वस्यं दिव्यं शक्तिं ददातु। डिसेम्बर् मासे मम कृते च पितृवाय कृते लाभप्रदं कृत्वा अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। अहं स्वदेशं समृद्धं कर्तुम् इच्छामि। अधिकं धनम् आगच्छति, न्यूनः व्ययः तत् कुरु। धनस्य सम्यक् उपयोगः करणीयः। पृथिव्याः प्रचारे अपि व्ययः भविष्यति। ऋणं मुक्तं कुरु। धनेन प्रगति कृत्वा अपि अहं परमजी सम्मुखे, सर्वेषां पृथिव्याः कार्यकर्तॄणां सम्मुखे च सर्वदा विनयशीलः भविष्यामि। चार्टर्ड अकाउण्टेण्ट् इत्यादयः मम पक्षे एव तिष्ठन्ति। अहम् आयवृद्धिपृथिव्याकक्षायां भागं गृह्णामि। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि अतिक्रम्य मम स्थगितं कार्यं शीघ्रं सम्पादयतु। डिसेम्बर् मासे यत् करोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु, यशः ददातु। अहम् अतीव उत्तम पृथिव्याः अभियानकः भवितुम् इच्छामि। अस्माभिः परमजीस्य प्राणिनः अन्वेष्टव्यः। मिशन पृथिव्याः कैलेंडर प्रत्येक गृहे अंतर्गत अहं सप्ताहे 1 10 घण्टापर्यन्तं मम क्षेत्र प्रत्येक गृहे पृथिव्याः कैलेंडर तथा गुड्लक पत्रकार्ड प्रदास्यामि। अहं प्रति बुधवासरे मासस्य अन्तिमदिने च मम अभियान कार्यस्य सूचनां डॉक्टर अजिताय करिष्यामि। अहं कृषकान् वक्ष्यामि। पृथिव्याः शक्त्या अधिकं सस्यं भविष्यति। पशूनां दुग्धस्य वृद्धिः भविष्यति। गुणवत्ता वर्धते। महत् लाभः भविष्यति। साहसं ददातु। अपरिचितेभ्यः पृथिव्याः इत्यस्य प्रचारार्थ साहसं ददातु। पृथिव्याः इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः पृथिव्याः कार्यकर्ता अस्मि। अन्येषाम् अपि करिष्यामि। डिसेम्बर् मासे हेमन्त ऋतु। अस्मिन् ऋतौ शरीरं मनः च स्वस्थं भवति। रोगप्रतिरोधक शक्तिः च वर्धते। शीत, मलेरिया, डेंगू आदि रोगेण पीडिताः न भवेयुः। यदि रोगः भवति तर्हि पप्रजलात् दूरं तिष्ठन्तु। मासस्य अन्तिमरविवासरे रोगनिवारण पृथिव्याः कक्षायां भागं गृह्णात्। मनः च मम कृते पृथिव्याः कृते सुखी कुरु। अहं नित्यं परमयोगं करिष्यामि। प्रतिदिनं 3 वारं परमयोगं च 3 वारं वा अधिकवारं विशेष परमयोगं च करिष्यामि। सद्बुद्धिः वर्धयन्तु। सम्यक् शीघ्रं च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषान् अपसारयतु। परम ध्याने दिव्यः अनुभवः भवतु। ऊर्जावान् उत्साही च तिष्ठतु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय पृथिव्याः सार्वजनिककार्यमपि कर्तव्यम्। शुक्रवासरे परमजी ध्यान कक्षायां भागं गृह्णामि। डिसेम्बर् मासे पृथिव्याः इत्यस्य तार्किकप्रचारार्थ विशेषबुद्धिं शक्तिं च ददातु। अहं जनान् वक्ष्यामि। भवतः ईश्वरे धर्मे विश्वासं कुर्वन्तः भवन्तु।
परन्तु पृथ्वीवाय इत्यस्य शक्तीनां यत्किमपि लम्बितं कार्य सम्पन्नं भविष्यति। रोगाः राहतं प्राप्नुयुः, आयः वर्धते। दैनिक ऑनलाइन पृथ्वीवाय कक्षा पृथ्वीवाय THF अथवा अन्येषु शाखा चैनलेषु प्रसारितं भविष्यति। राष्ट्रव्यापी अहं सम्पूर्णे विश्वे विपत्तिग्रस्तानां जनानां कृते गुड्लक् पत्रकार्ड् अर्पयिष्यामि, तेभ्यः परमयोगं च पाठयिष्यामि। अहं जनान् पृथ्वीवाय इत्यस्य 3 महान् सूत्राणि वदन् एव भविष्यति। सत्यं, पृथ्वीवाय कार्याणि सम्पादयति। विश्वे एतादृशी विधिः नास्ति यस्मिन् पृथ्वीवाय शक्ति न चलिता। पात्रता, प्रामाणिकता, आज्ञापालन, वीरता। हसन भव, मां हसन भव। पृथ्वीवाय कक्षासु उपस्थिताः भवन्तु, उमरगामं गच्छन्तु। जयघोष। उपदेशं विना मोक्षः नास्ति। मम कुले शान्तिः सुखं च भवतु। मया अनावश्यक क्रुद्धं न कर्तव्यं। बालकाः अग्रे गच्छन्ति, उत्तमाः भवन्ति, तेषां सम्यक् मार्गदर्शनं प्राप्नुवन्तु। उत्तमं संगतिं प्रदत्वम्। अध्ययनेषु स्मृतिं शक्तिं वर्धयन्तु। परीक्षायाम् उत्तमाः अङ्काः प्राप्ताः। मम बुद्धिं ददातु। बालकान् सम्यक् मूल्यानि ददातु। सत्यं शिक्षयतु। पृथ्वीवाय शिक्षयतु। अहं प्रतिदिनं कुशलं छात्रं परं निवेदं पाठयिष्यामि। परं विद्यामन्त्रदीक्षां च प्रदास्यामि। गृहे धनवृद्धिहेतु परं लक्ष्मीमन्त्रदीक्षा अपि गृह्णामि। पृथ्वीवाय गर्भगीता पठिष्यति। पितृभ्यः शान्तिं ददातु। पितृदोष वास्तुदोष सर्वदोषहरे। पनोति ग्रहाणां दुष्प्रभावः। शत्रुस्य दुष्टदृष्टि, हानिकारक संगति, ऊर्ध्ववायुः, भूताः, आर्थिकसमस्याः, दुर्घटना, अग्निः, भूकम्पः, तूफान, प्राकृतिकविपत्तिः, नकारात्मकविचाराः इत्यादिभ्यः बाधाभ्यः मम परिवारस्य च रक्षणं कुर्वन्तु। इदम् उमरगाम PDME यात्राकक्षायां भागं गृहीत्वा पितृदोषात् मुक्तिं प्राप्तुं सहायकः भवति। गम्भीरस्थितिः न उत्पद्यते। यदि आगच्छति तर्हि अहं पृथ्वीवाय शक्तिना सह पारं करिष्यामि। उमरगामे परमजीनां PDME शक्ति, कुम्भशक्ति, इच्छापूर्तिशक्ति स्थापितः अस्ति। उमरगाम पृथ्वीवाय केन्द्रं गत्वा इच्छा शीघ्रं पूर्णा भवति। उमरगाम PDME अधिक पृथ्वीवाय शक्ति इच्छुक कट्टर पृथ्वीवायकर्ता परमजी इत्यस्य आदेशानुसारं यात्रां निरन्तरं करिष्यति। उमरगाम PDME यात्राकक्षा डिसेम्बर् 24 रविवासरः प्रातः 9 वादने समुद्रतट पितृशान्ति परमयोग। प्रातः 10 वादने PDME केन्द्र पृथ्वीवाय यज्ञकक्षा। उमरगाम पृथ्वीवाय केन्द्रे आगन्तु। मोबाइल +91 88 499 69887 सूचयिष्यति। अहं पृथ्वीवाय पञ्चाङ्गे लिखितान् सर्वान् उत्सववर्ग प्रेमेण आचरिष्यामि। मासिक छात्रकक्षा डिसेम्बर् 3, मासिक शिवरात्रि डिसेम्बर् 11, अमावस्या डिसेम्बर् 12, गीता जयंती कक्षा प्रारंभ। गीता जयंती नित्य पृथ्वीवाय प्रचार पर्व आरंभ। डिसेम्बर् 22तः 18 दिनानि यावत्
दत्तजन्मोत्सव डिसेम्बर् षड्विंशतिः। डॉक्टर अजितः यूट्यूबे 2-3 मिनिट् यावत् वीडियो मध्ये जनानां प्रश्नानाम् उत्तरं दत्तवान् अस्ति। अहं तत् पश्यामि। अक्टोबर् मासे डॉक्टर अंजलि शर्मा परिवारेण इंदोर नगरे उत्तमं पृथ्वीवायु प्रचारयात्रायाः आयोजनं कृतं। रेखाबेन, मयूरीबेन, पवन पटेल च उत्तमं प्रचारं कुर्वन्तौ। अनेक स्थानेषु पृथ्वीवायु कक्षायाः आयोजिताः आसन्। अहम् अपि स्वक्षेत्रे 2-5 दिवसपर्यन्तं पृथ्वीवायु प्रचारयात्रायाः आयोजनं करिष्यामि। नवम्बर् मासे अमीक्षा माता कलकत्ता पृथ्वीवायु प्रचारयात्रायां कृतवान्। अमीक्षा माता, भाविन कंसारा, डॉक्टर अजित इत्यादि उमरगामे निवसते। अहम् अपि मम सुविधानुसारं कतिपयदिनानि उमरगाम नगरे एव तिष्ठामि। डिसेम्बर् मासस्य प्रारब्धः परमजि भवद्भ्यः अर्पणं। मम भाग्यं भद्रं कुरु। अस्य कारणात् अहम् अस्य मासिकस्य परम निवेदनस्य बहुधा प्रचारं करिष्यामि। अहम् अस्मिन् मासे उत्तमं कार्यं करिष्यामि। पृथ्वीवायु कर्मचारिणां सेवां करिष्यामि। तेषां सम्मानं करिष्यामि। सर्वेषां प्रति च उत्तमं व्यवहारं करिष्यामि। पृथ्वीवायु केन्द्रं स्वच्छं च स्थापयिष्यामि। वर्तमानसमये अपेक्षया मां सुखी, समृद्धं, शान्तं, स्वस्थं, आनन्दितं, शक्तिशालीं, शूरं च कुरु। पृथ्वीवायु इत्यस्य शक्तीनां मम डिसेम्बर् मासः उत्तमः आसीत्। आवश्यकता अनुसार रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजितः मोबाइल नंबर +91 8160 711 859 संपर्कं करिष्यति। पप्रवादशम् इच्छापूर्णता एव अहं परमजि प्रति धनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्तु। दास्यामि अथवा परमजि 1 लीटरं जलं वा 1 पुष्पं वा अर्पयिष्यामि। पप्रवा 11 इच्छा पूर्णा अभवत् तदा अहम् एकं नूतनव्यक्तिं कृते गुड्लक् पप्रकार्ड् प्रदास्यामि। पृथ्वीवायु कैलेण्डरस्य विषये सूचनां दास्यति। एकम् ऑनलाइन पृथ्वीवायु कक्षायां भागं गृह्यात्। पृथ्वीवायु वेबसाइट p3ythf.com इति स्थानं गमिष्यति। मम चमत्कारिकं पृथ्वीवायु अनुभवं वाट्सएप द्वारा 1-2 मिनिट् यावत् प्रेषयिष्यति। मम गृहे पृथ्वीवायु परमज्ञान पत्रिका वितरिता भविष्यति। इति मासिक परम निवेदन तस्य फलं च परमजि भवद्भ्यः अर्पणम्।